श्रीगुरुभ्यो नमः। हरिः ओम्। उग्रो जज्ञे वीर्यादस्वधावाञ्चक्रिरपो नर्योजत्कारिष्यन् जग्मिर्जुवा नृषदानमवो ओभिस्त्रातान इन्द्र एना सोमहश्चित् हन्ता आवृत्रमिन्द्रशूषुवानः प्रावीन्नु वीरो जारितारामूति कर्ता आसुदासे अहवा उलोकन्दाता वसुमुहुरादाशुषे एभूत् युद्धमो आनर्वाखाजकृत्समद्वा शूरः सत्राषाज्जनुषेमशा अह्ला व्या आस इन्द्रः प्रतानास्वोजा अधा विश्वं शत्रुयन्तं जघान उभेचीदिन्द्ररोदासी महित्वा पप्राथत वीशीभिस्तु विष्मः निवज्रमिन्द्रो हरिवान् मिमिक्षन्त् समन्धा सामदे एषु वा उवोच वृषा आजजान वृषाणं व्रणा आजतमोचिन्नारी नर्यं ससुव प्रदस्ये एनानीरधनृभ्यो अस्ति नः सत्त्वा आगवेशानः स धृष्णुः नोचित् सभ्रे एष ते जनो नरे एषन्मनोजो अस्य घोरमाविवा आशात् यज्ञैर्य इन्द्रे दधाते दुवां शिक्षयत्स राजऋतपारतेजाः यदिन्द्रपूर्वो अपाराज शिक्षन्न दज्यायान् कनीयसो देष्णम् अमृत इत्पर्या आसीत दूरमाचित्रचित्र्यं भरारयिन्नाः यस्ता इन्द्रप्रियोजनो ददा आशदसन्निरेके अद्रिवस्सखा आते वजन्ते ए अस्यां सुमतौ च निष्ठास्यामवरूथे अघ्नातो नृपीतौ एष स्तोमो अचिक्रदद्वृषा आत उतस्तामुर्माघवन्नक्रपिष्ट राजस्कामो जरितारन्त आगन्त्वमङ्गशक्रवस्व आशाकोनः सना इन्द्रत्वजाताया इषेधास्त्मना आचजे मघवा आनो जुनन्ति वस्वेषु ते जरित्रे अस्तु शक्तिर्यूयं पातस्वस्तिभिः सदा नः असा आविदेवङ्गोर्जीकमन्धोऽन्यस्मिन्निन्द्रो जनुषे मुवोच बोधा आमसित्वा हरिदश्वदज्ञैर्बोधा आनस्तोममन्धा सोमदेषु प्रजन्ति यज्ञं विपजन्ति बर्हिः सो ममादो विदथे दुध्रवा आचः न्युभ्रियन्ते यशसो गृभादा दूर उपब्दो वृषाणो नृषाचाः त्वमिन्द्रस्रवीतवा अपस्कः परिष्ठिता अहीना शूरपूर्वीः त्वद्वा आवक्रे रथ्यो ओनधेनारे जन्ते विश्वा आकृत्रिमाणि भीषा भीमो विवेशायूथेभिरेषामपांसि विश्वानरिदाणि विद्वान् इन्द्रः पुरोजर्हृषाणो विदूथोद्विवज्राहस्तो महिना जाघान न जातवा इन्द्रजूजुवुर्नो न वन्दानाशविष्ठवेद्याभिः सशर्धदर्जो विषूणस्य जन्तोर्माशिष्णदे एवा अपि गुरुरतन्नाः अभिक्रत्वेन्द्रभूरुधज्मन्नते विव्यं महिमानं व्रजांसि स्वेनाहि वृत्रं शवासा जघन्थन शत्रुरन्तं विविदद्युधाते देवाश्चित्ते असुरजा आदपूर्वेऽनुक्षत्रादामिम्रे सहांसि इन्द्रो मघानि दयते विषह्येन्द्रं वाजस्य जोहुवन्तसातौ कीरिश्चिद्धित्वामवासे जुहावेशानमिन्द्रसौभागस्य भूरेः अवो बभूथ शतमूते अस्मे आभिक्षत्तुस्त्वा वातो वरूता सखा आजस्त इन्द्र विश्वः स्याम नमो वृधासो महिनाता रुद्र वन्वन्तु स्माते वासा समीके एभीतिमर्जो वनुषां शवांसि सना इन्द्रत्वजाताया इषेधास्त्मना आचदे मघवा आनो जुनन्ति वस्वीषु ते जरित्रे अस्तु शक्तिर्यूयं पातस्वस्तिभिः सदा नः पिबासो मामिन्द्रमन्दातु त्वाजन्ते सुषावा हरदश्वाद्रिः सोतुर्बाहुभ्यां सुजातो नार्वा यस्ते मदो युज्यश्चारुरस्तिजेनावृत्राणि हरदश्वहंसि सत्त्वामिन्द्रप्रभुवसो ममत्तु बोधासु मे मघवन्वाच मे मायान्ते वसिष्ठो अर्चाति प्रशस्तिम् इमा ब्रह्मा सधमादे जुषस्व श्रुधि हवं विपिपानस्याद्रेर्बोधा विप्रस्यार्चातो मनीषां कृष्वादुवांस्यन्तामास चेमा न ते गिरो अपि मृष्येतुरस्य न सुष्टुतिमा सूर्यस्य विद्वान् सदा आते नाम स्वदशो विवक्मि भूरिहि ते सवा नामानुषेषु भूरि मनीषी हावते त्वामित मारे अस्मन्माघवञ्ज्योक्काः तुभ्येदिमा सबाना शूरविश्वा तुभ्यं ब्रह्मा आणि हव्याना कृणो तुभ्यं ब्रह्मा आणि वर्धाना कृणोमि त्वन्नृभिरहव्यो विश्वधा आसि नो चिन्नुते मन्यामानस्य दस्मोदश्नुवन्ति महिमानामुग्र न वीर्यामिन्द्रतेन राधाः ये च पूर्वरुषादोदे च नूत्ना इन्द्रब्रह्मा आणि जनजन्त विप्राः अस्मे ते सन्तु सख्या शिवानी यूयं पातस्वस्तिभिः सदा नः उदुब्रह्माण्यैरतश्रवस्येन्द्रं समर्जे माहया वसिष्ठ आयो विश्वानि
शवासा ततानो पश्रोताम ईवातो वचांसि अजामि घोषा इन्द्रदेवजामि रिरज्यन्तदच्छुरुधो विवाचि न हि स्वमादुश्चिकिते जनेषु तानीदं हांस्यति पर्ष्यस्मान् युजेरथं गवेषाणं हरिभ्यामुपब्रह्माणि जुजुषाणमस्थुः विवाधिष्टस्य रोदासी महित्वेन्द्रो वृत्रान् यप्रतीजाघन्वान् आपश्चित् पिप्युस्तर्जो ओनगावो नक्षन्द्रतञ्जारितारस्त इन्द्र याहि वायुर्ननियुतो नो अच्छा त्वं हि धीभिर्दजासे विवाजान् ते त्वामदा इन्द्रमादयन्तु शुष्मिणन्तु विराधा सञ्जरित्रे एको देवत्रादजासे हिमर्ता आनस्मिन् छूरसवाने मादजस्व एवेदिन्द्रं वृषाणं वज्राबाहुं वसिष्ठासो अभ्यर्चन्त्यर्कैः सनस्तुतो वीरवद्धातु गोमद्यूयं पात स्वस्तिभिः सदा नः योनिष्ट इन्द्र सदाने अकारितमानृभिः पुरुहूत प्रजाहि असो यथा नो वितावृधे च ददो वसूनि ममदश्च सोमैः गृभीतन्ते मना इन्द्रद्विबर्हा अस्सुतः सोमः परीषिक्ता मधूनि विसृष्टधेना भरते सुभृक्तिरिजमिन्द्रञ्जोहूवती मनीषा आनो दिव आपृथिव्यार्जीषिन्निदं बर्हिः सोमपेया आजजाहि वहन्तु त्वा हराजो मद्रियञ्च माङ्गूषमच्छा आतव सम्मदा आज आनो विश्वाभिरूतिभिः सजोषा ब्रह्माजुषाणो हरजश्वदाहि वरीवृजत्स्थवीरेभिः सुषिप्रास्मे दधद्वृषाणं शुष्मामिन्द्र एष स्तोमो मह उग्राजवाहे धुरी ईवात्यो न वाजयन्नधायि इन्द्रत्वादमर्क ईट्टे वसूनान् दिवि वद्यामधीनश्रोमातन्धाः एवाना इन्द्रवार्यस्य पूर्धिप्रते महीं सुमतिं वेविदाम इशं पिन्वमघवद्भ्यः सुवीरायूयं पात स्वस्तिभिः सदा नः आते मह इन्द्रोत्युग्रसमन्यवोजत्समरन्तसेनाः पतातिदिद्युन्नरजस्य बाह्वोर्माते मनो विश्वद्र्या अग्विचारीत् निदुर्ग इन्द्रश्नथिह्यमित्रा नभियेनो मर्ता आसो अमन्ति आरेतं शंसं कृणुहि नित्सोरानो भरसंभराणं वसूनां शतन्ते क्षिप्रिन्नूतजस्सुदासे सहस्रं शंसा उतरातिरस्तु जहिवधर्मनुषो मर्त्यस्यास्मे द्युम्नमधिरत्नं च धेहि त्वावातो हि इन्द्रक्रत्वे अस्मित्वात् त्वावातो वितुशूररातौ विश्वेदहानितविशीव उग्रं ओकः कृणुष्व हरिवो नमर्धीः कुत्सा एते हरिदश्वादशूषमिन्द्रे सहो देवजूतमिजानाः सत्राकृधिसुहना शूरवृत्रा वयन्तरुत्राः सनुजामवाजम् एवाना इन्द्रवार्यस्य पूर्धिप्रते महीं सुमतिं वेविदाम इशं पिन्वमघवद्भ्यः सुवीरायूयं पात स्वस्तिभिः सदा नः न सोम इन्द्रमसूतो ममादना ब्रह्माणो मघवानं सुतासाः तस्मा उक्तं जानदे जज्जुजोषन्द्रवन्नवीदशृणवद्यथा नः उक्थ उक्थे सोम इन्द्रं ममादनीथे नीथे मघवानं सुतासाः यदि सबाधः पितरन्न पुत्राः सा मानदक्षा अवासे हवन्ते चकारता कृणवन्नूनमन्यायानि ब्रुवन्ति वेधसस्सुतेषु जनीरिवपतिरेकः समानो निमा आमृजे पुर इन्द्रस्सु सर्वाः एवातमा आहुरुत शृण्व इन्द्र एको विभक्ता तरणिर्मघानां मिथस्तुरा ऊतरोदस्या पूर्वीरस्मे भद्राणि षष्ठतप्रियाणि एवावसिष्ठ इन्द्रामूतजेन्द्रन् कृष्टीनां वृषभं सुते गृह्णाति सहस्रिण उपानो माहि वाजा अन्यूयं पात स्वस्तिभिः सदा नः इन्द्रन्नरो नेमधीता हवन्ते यत्पार्या आयुनजाते धिजस्ताः शूरो नृषा आताशवासश्चकान आगोमातिव्रजे भाजा त्वन्नाः य इन्द्रशुष्मो मघवन्ते अस्ति शिक्षा सखिभ्यः पुरुहूत नृभ्याः त्वं हि दृढामाघवन् विचेता अपआवृधिपरिवृतन्नराधाः इन्द्रो राजा जगातश्चर्षणी नामधीक्षमि विषुरूपं यदस्ति ततो ददाति दाशुषे वसूनिचो दद्राध उपस्तुतश्चिदर्वाक् नोचिन्न इन्द्रो मघवासहूति दानो वा जन्निजामते न ऊति अनूनायस्य दक्षिणा पीपाया वामनृभ्यो अभिवीता सखिभ्यः नु इन्द्रराजे वरीवस्कृधी न आते मनो ववृत्यामघाय गोमदश्वा वद्रथा वद्यन्तो यूयं पात स्वस्तिभिः सदा नः ब्रह्माण इन्द्रोपायाहि विद्वानर्वाञ्चस्ते हराजः सन्तु युक्ताः विश्वे चिद्धित्वा विहवन्तमर्ता अस्माकमिच्छृणुहि विश्वमिन्व हवन्त इन्द्रमहिमा व्यानड्ब्रह्म यत्पासीशवसिन्दृषीणाम् आयद्वज्रन्दधिषे हस्ता उग्रघोरः सन्कृत्वा जनिष्ठा अशाल्हः
तव प्रणीतीन्द्रजोहुवानान् संयन्द्रन्नरोदासीनिनेथ महे क्षत्रार्षवासे हि जज्ञेतु तुजिञ्चित्तु तुजिरशिष्णत् एभिर्न इन्द्राःभिर्दशस्य दुर्मित्रासो हि क्षितजः पवन्ते प्रतियच्चष्टे अनृतमनेन अवद्विता वरुणो मायीनः सात् वोचे मेदिन्द्रं मघवान् मेनं महोराजो राधासो यद्ददन्नः यो अर्चातो ब्रह्माकृतिमविष्टो यूयं पात स्वस्तिभिः सदा नः अयं सोमा इन्द्रतुभ्यं सुन्वआतु प्रजा हि हरिवस्तदोकाः पिबात्वा अस्य सुषूतस्य चारोर्ददो मघानि मघवन्नियानः ब्रह्मन् वीरब्रह्माकृतिञ्जुषाणोर्वाचीनो हरिभिर्जाहितूयम् अस्मिन्नुषसवाने मादजस्वोपब्रह्माणि शृणव इमानाः काते अस्त्यरङ्कृतिः सूक्तैः कदा नूनन्ते मघवन्दाशेम विश्वामतीरातातने त्वाजाधाम इन्द्रशरणवो हवेम उतो घाते पूरुष्या आ इदा आसन्येषां पूर्वेषामश्रेणोर्षीणाम् अधाहन्त्वा मघवञ्जो हवेमित्वन्न इन्द्रासि प्रमातिः पितेव वोचे मेदिन्द्रं मघवान् मेनं महोराजो राधासो यद्ददन्नः यो अर्चातो ब्रह्माकृतिमविष्टो यूयं पात स्वस्तिभिः सदा नः आनो देवशवासायाहि शुष्मिन् भव आवृध इन्द्रराजो अस्य महेन्द्रम्नाया नृपते सुभद्रमहि क्षत्रादपौंस्यादशूर हवन्त उत्वा हव्यं विवाचितनुशूराः सूर्यस्य सातौ त्वं विश्वेषु सेन्यो जनेषु त्वं वृत्राणि रन्धजा सुहन्तु अहायदिन्द्रसुदिना अव्युच्छान्दधो यत्केतुमुपमं समत्सु न्या अग्निस्सीददसूरो न होता आहुवानो अत्रासु भगाय देवान् वयन्ते ता इन्द्रजे च देवस्तवन्तशूर ददातो मघानि यच्छा आसूरिभ्या उपमं वरूथं स्वाभुवो जननामश्नवन्त वोचे मेदिन्द्रं मघवान् मेनं महोराजो राधासो यद्ददन्नः यो अर्चातो ब्रह्माकृतिमविष्टो यूयं पात स्वस्तिभिः सदा नः प्रव इन्द्राजमादानं हृदश्वाजगायत सखा आजस्सोमपावने शंसे दुग्धं सुदानाव उतद्युक्षं यथा नराः चक्रमा सत्यराधसे त्वन्ना इन्द्रवाजयुस्त्वं गव्युष्यातक्रतो त्वं हिरण्यदुर्वासो वयमिन्द्रत्वादवोऽभिप्रणो नमो वृषन् विद्धि त्वा अस्य नो वसो मानो निदे च वक्ता वेर्योरन्धीररावुणे त्वे अपि क्रतुर्मम त्वं वर्मा आसि सप्रथः पुरो योधश्चावृत्रहन् तजा प्रतिब्रुवे युजा महां उतासि यस्य तेनु स्वधावारी सहाः मम्नाते इन्द्ररोदासि तन्त्वा आमरुत्ताति परिभुवद्वाणी सजावारी नक्षामाणा सहद्युभिः ऊर्ध्वासस्त्वान् विन्दावो भुवन्दस्ममुपद्यवि सन्ते नमन्तकृष्टजाः प्रवो महेमाहि वृधे भरध्वं प्रचेतसे प्रसूमतिं कृणुध्वं विशः पूर्वीः प्रचाराचर्षणिप्राः उरुव्यचासे महिने सुवृत्तिमिन्द्राज ब्रह्मा जनजन्त विप्राः तस्य व्रतानि न मीनन्ति धीराः इन्द्रं वाणीरनुत्तमन्युमेव सत्रा राजानन्दधिरे सहध्यै हर्यश्वाजबर्हजा समापीन् मोषित्वा वाघतश्च नारे अस्मन्निरीरमन् आरात्ताच्चित्सधमादन् आगाहीह वासन्नुपश्रुधि इमे हिते ब्रह्मकृतस्सुते स चामधौ नमक्ष आसाते इन्द्रे कामञ्जरितारो वसूदवो रथेन पादमादाधुः राजस्कामो वज्राहस्तं सुदक्षिणं पुत्रो न पितरं हुवे इम इन्द्राय सुन्विरे सोमा आसो दध्याशिरः तां आमदाद वज्रहस्तपीतदे हरिभ्याह्योक आ श्रवच्छुत्कर्ण ईयते वसूनान्नो चिन्नो मर्धिषद्गिराः सद्यश्चिद्यः सहस्राणि शताददन्न किर्दित्सन्तमामीनत् स वीरो अप्रातिष्कुत इन्द्रेण शूशुवेन्द्रभिः यस्ते गभीरासवाना निवृत्रहंसुनोत्याच धावाति भवावरूथं मघवन्मघो नायत् समजासि शर्धातः वित्वाः तस्य वेदानं भजे मह्यादूनाशो भरागयं सुनोता सोमपावने सोममिन्द्राय वज्रिणे पचाता पक्तिरवासे कृणुध्वमित् प्रणन्नित् प्रणते मयाः मास्रेधत सोमिनो दक्षातामहे कृणुध्वं राज आतुजे तरनिरिज्जायति क्षेति पुष्याति न देवासः कवत्नवे न किस्सुदासो रथं पर्यासनरीरमत् इन्द्रोजस्याविताजस्या मरुतो गमत्सगोमातिव्रजे गमद्वाजं वाजयन्निन्द्रमर्त्यो यस्य त्वमाविता भुवाः अस्माकं बोध्यवितारथा आनामस्माकं शूरनृणाम् उदिन्वस्य रिच्यतें शोधनन्न जिज्ञुषाः य इन्द्रो हरिवान्नदाभन्ति तं रिपो दक्षं दधाति सोमिनि मन्त्रमखर्वं सुधीतं सुपेशा सन्दधात यज्ञेष्वा
पूर्वीश्च न प्रसीतयस्तरन्ति तञ्य इन्द्रे कर्माणा भुवात् कस्तमिन्द्रत्वा वासुमामर्त्यो दधर्षति श्रद्धा इत्ते मघवन्पार्ये दिवि वाजीवाजं सिशासति मघो न स्म वृत्रहत्येषु चोदयये दधाति प्रिदावसु तव प्रणीति हरिदश्वसूरिभिर्विश्वातरे मधुरिता तवेदिन्द्रावमं वसु त्वं पुष्यसि मध्यमं सत्रा विश्वस्य परमस्य राजसि निकिष्ट्वा गोषो वृण्वते त्वं विश्वस्य धनदा आसि श्रुतो जयीं भवन्त्याजयाः तवायं विश्वः पुरुहूतपार्थिवो वस्युर्नामाभिक्षते यदिन्द्रजा वा तस्त्वमेतावादहमीशीज स्तोतारमिद्दीधिषे जरदावसो न पापत्वाजा रासीज शिक्षे जमिन्माहजते दिवे दिवे राज आकूहचिद्विदे न हि त्वदन्यन्माघवन्न आप्यं वस्यो अस्ति पिता च न तरनिरित्सीशासति वाजं पुरन्ध्याजुजा आव इन्द्रं पुरुहूतन्नामे गिरा नेमिन्तष्टे वसुद्रुवम् न दुष्टुतिमर्त्यो विन्दते वसुनस्रेधन्तं रजिर्नाशत् सुशक्तिरिन्माघवन्तुभ्यं मा वाते देष्णयत्पार्ये दिवि अभित्वा शूरनो नुमो दुग्धा इव धेनवाः ईशानमस्य जगातस्पर्दृशमीशानमिन्द्रतस्थुषाः न त्वावाङ् अन्यो दिव्यो न पार्थिवो न जातो न जानिष्यते अश्वादन्तो मघवन्निन्द्रवाजिनो गव्यन्तस्त्वा हवामहे अभिशतस्तदा भरेन्द्रज्यादः कनीयसः पुरोवसुर्हिमाघवन् सनादसि भरे भरे च हव्याः पराणुदस्वमघवन्न मित्रान् सुवेदानो वसूकृधि अस्माकं बोध्यपितामहा धने भवा आवृधः सखीनाम् इन्द्रक्रतुन् आभारपिता पुत्रेभ्यो रथा शिक्षाणो अस्मिन् पूरुहूतजामानि जीवा ज्योतिरशीमहि मानो अज्ञातावृजना दुराध्यो ओमाशीवासो अवक्रमुः त्वया आवदं प्रवतश्चश्वातीरपोति शूरतरामसि श्वित्यञ्चो मा दक्षिणतस्कापर्दाधियं जिन्वासो अभिः प्रामन्दुः उत्तिष्ठन् वोचे परिबर्हिषो नृन्नमे दूरादवीतवे वसिष्ठाः दूरादिन्द्रामनयन्नासु तेनातिरो वै शन्तमतिपान्तामुग्रं पाशद्युम्नस्य वायतस्य सोमा अत्सुतादिन्द्रो वृणीता वसिष्ठान् एवेन्नुकं सिन्धूमेभिस्ततारेवेन्नुकं भेदमेभिर्जघान एवेन्नुकं दाशराज्ञे सुधा सम्प्रावदिन्द्रो ब्रह्माणा वो वसिष्ठाः जुष्टीनरो ब्रह्माणा वः पितॄणामक्षामव्यजन्न किल आर्षाथ यच्छक्वारीषु बृहतारवेणेन्द्रेषु स्ममदाधाता वसिष्ठाः उद्यामिवे तृष्णजो नाथितासोदीधजुर्दाशराज्ञे वृतासाः वसिष्ठस्य वत इन्द्रो अश्रो दुरुन्तृत्सुभ्यो अकृणोदु लोकं दण्डा इवेद्गो अजानास आसन् परिच्छिन्ना भरता अर्भकासाः अभावच्च पुर एता वसिष्ठ आदित्रित्सूनां विशो अप्रथन्त त्रिदः कृण्वन्ति भुवानेषु रेतस्तिस्रः प्रजा आर्या ज्योतिरग्राः त्रजो घर्मासा उषसं सचन्ते सर्वाङ् इत्ताङ् अनु विदुर्वसिष्ठाः सूर्यस्येव वक्षथो ज्योतिरेषां समुद्रस्येव महिमा गाभीरः वातस्येव प्रथवो नान्येन स्तोमो वसिष्ठा अन्वेतवेवः त इन्निन्यं हृदाजस्य प्रकेतैः सहस्रावल्शमभिसञ्चारन्ति यमेना ततं पारधिं वयन्तोऽप्सरस उपासे दुर्वसिष्ठाः विद्युतो ज्योतिः परिसञ्जिहानं मित्रावरुणाय दपश्यतां त्वा तत्ते जन्मोतैकं वसिष्ठागस्त्यो यत्वा विश आजभार उतासी मैत्रावरुणो वासिष्ठोर्वश्या ब्रह्मन्मनसोऽधिजातः द्रप्सं स्कन्नं ब्रह्माणा दैव्येन विश्वे देवाः पुष्कारे त्वा ददन्त सप्राकेत उभजस्य प्रविद्वान् सहस्रादान उत वासदानः यमेना ततं पारधिं वायष्यन्नप्सरसः परिजज्ञे वसिष्ठः सत्रेहा जाता वीशिता नमोभिः कुम्भेरेतस्य शितुः समानं ततो हमान उदीजाजमध्यात् ततो जातमृषीमाहुर्वसिष्ठम् उक्थभृतं सामभृतं बिभर्तिग्रावाणं बिभ्रत्प्रवादात्यग्रे उपैनमाध्वं सुमनस्य माना आवो गच्छाति प्रतृतो वसिष्ठः प्रशुक्रैतु देवी मानीषा अस्मत्सुतष्टो रथो न वाजी विदुः पृथिव्या दिवो जनित्रं शृण्वन्त्यापो अधक्षरन्तीः आपश्चिदस्मै पिन्वन्त पृथ्वीर्वृत्रेषु शूरामं सन्त उग्राः आधूर्ष्वस्मै दधाताश्वानिन्द्रो न वज्रीहिरण्यबाहुः अभिप्रस्थाता हे वजज्ञयाते स्थाता हे वजज्ञे
स्ताता एव यज्ञयाते एव पत्मन्त्मना हिनोत त्मना समत्सु हिनोता यज्ञं दधात केतुञ्जना आजवीरम् उदस्य शुष्माद्भानुर्नार्तबिभर्ति भारं पृथिवी न भूमा ह्वयामि देवां अयातुरग्ने साधन्नृतेन धिजं दधामि अभिवो देवीं धिजं दधिध्वं प्रवो देवत्रा वाचं कृणुध्वम् आचष्ट आसां पाथो नदीनां वरुण उग्रसहस्राचक्षाः राजा आराष्ट्राणां पेशो नदीनामनुत्तमस्मै क्षत्रं विश्वायु अविष्टो अस्मान् विश्वासु विक्ष्वद्युं कृणोत शंसन्निनित्सोः व्येतु दिद्युद्विषामशे वायुजोत विश्वग्रपस्तनूनाम् अवीन्नो अग्निरहव्यान्नमोभिः प्रेष्ठो अस्माधाजिस्तोमाः सजोर्देवेभिरपान्नपातं सखाजं कृध्वं शिवो नो अस्तु अब्जामुक्थैरहिं गृणीशे बुध्ने नदीनां रजस्सु शीदन् मानोहिर्बुध्न्यो ऋषेधान्मा यज्ञो अस्य श्रीधृतायोः उतना एषु नृशश्रवो धुःप्रराये जन्तु शर्धन्तो अर्यः तपन्ति शत्रुं स्वार्णभूमा महासेनासो अमेभिरेषाम् आयन्नः पत्नीर्गमन्त्यच्छात्वष्टासु पाणिर्दधातु वीरान् प्रतीनस्तो मन्त्वष्टाजुषे तस्यादस्मे अरमातर्वसूदुः तानो रासन्द्रातिशाचो वसून्यारोदासी वरुणानि शृणोतु वरुत्रीभिः सुशरणो नो अस्तु त्वष्टासु दत्रो विदाधातु राजाः तन्नो राजः पर्वतास्तन्न आपस्तद्रातिशाच ओषाधीरुतद्यौः वनस्पतिभिः पृथिवी सजोषा उभे रोदासी परीपासतो नः अनुतदुर्वीरो दासी जिहातामनुद्युक्षो वरुण इन्द्रासखा अनुविश्वे मरुतो ये सहासो राजस्यामधरुणन्धिदध्यैः तन्न इन्द्रो वरुणो मित्रो अग्निराप ओषाधीर्वनिनो जुषन्त शर्मन्स्याममरुता आमुपस्थे यूयं पातस्वस्तिभिः सदा नः शन्ना इन्द्राग्निभावताम भिषन्न इंद्रा वरुणा रातहुव्या शमिन्द्रा सोमा आसुविता दशयो शन्न इंद्र आपूषणा वाजा सातौ शन्नो भगशमु नशंसो अस्तु शन्नः पुरन्धिशमु सन्तु राजाः शन्नः सत्यस्यासुरमस्य शंसः शन्नो अर्यमा पूर्जातो अस्तु शन्नो धाता शमु धर्तानो अस्तु शन्ना उरुचि भावतु स्वधाभिः शम्रोदासी बृहति शन्नो अदृश्यन्नो देवानां सुहवानि सन्तु शन्नो अग्निर्ज्योतिरनीको अस्तु शन्नो मित्रा वरुणा वश्विनाशं शन्नः सुकृतां सुकृतानि सन्तु शन्ना इशिरो अभिवातु वाताः शन्नो द्यावा पृथिवी पूर्वहूतौषमन्तरिक्षं दृशजे नो अस्तु शन्न ओषाधीर्वनिनो भवन्तु शन्नो रजासस्पतिरस्तु जिष्णुः शन्न इन्द्रो वसुभिर्देवो अस्तु शमा आदित्येभिर्वरुणस्तु शंसाः शन्नो रुद्रो रुद्रेभिर्जलाशन्नस्त्वष्टाग्नाभिरिह शृणोतु शन्नः सोमो भवतु ब्रह्म शन्नः शन्नो ग्रावाणः शमु सन्तु यज्ञाः शन्नः स्वरूणां मितजो भवन्तु शन्नः प्रस्वा अश्वं वस्तु वेदीः शन्नः सूर्या उरुचक्षा उदेतु शन्नश्चतस्रः प्रदिशो भवन्तु शन्नः पर्वता ध्रुवजो भवन्तु शन्नः सिन्धावश्यमु सन्तापाः शन्नो अदितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुतस्वर्काः शन्नो विष्णुशमु पूषानो अस्तु शन्नो भवित्रं शं वस्तु वायुः शन्नो देवः सावितात्राजामानः शन्नो भवन्तु उषसो विभातीः शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्नः क्षेत्रस्य पतिरस्तु शम्भुः शन्नो देवा विश्वदेवा भवन्तु शं सरस्वती सह धीभिरस्तु शमाभिषाचः शमूरातिशाचः शन्नो दिव्याः पार्थिवाः शन्नो अप्याः शन्नः सत्यस्य पताजो भवन्तु शन्नो अर्वन्तः शमु सन्तु गावाः शन्नार्भवः सुकृतस्सु हस्ताः शन्नो भवन्तु पितरो हवेषु शन्नो अज एकापात् देवो अस्तु शन्नो हिर्बुध्न्या अश्वं सामुद्रः शन्नो अपान्नपात् पेरुरस्तु शन्नः पृश्निर्भवतु देवगोपा आदित्या रुद्रावसावो जुषन्तेदं ब्रह्म क्रियमाणन्नवीजः शृण्वन्तु नो दिव्याः पार्थिवासो गोजाता उत ये यज्ञियासः ये देवानां यज्ञियानां मनोर्यजत्रा अमृतार्तज्ञाः तेनो रासन्तामुरुगाय मध्य यूयं पातस्वस्तिभिः सदा नः शंवातीः पारायन्त्येते तं पृच्छन्ति वचो जुजा अभ्यारन्तं यमाके तुञ्य एवेदमिति ब्रवन् भासाके तुं परिसृतं भारातीर्ब्रह्मवर्धानीः सञ्जानाना महिमाता ज एवेदमिति ब्रवात् इन्द्रस्तं किं विभुं प्रभुं भानुनेयं सरस्वतीं येना सूर्यमरोच यद्येने मे रोदासी उभे जुषस्वाग्ने अङ्गिरः काण्वं मे ध्यातिथिं मा त्वा सोमस्य बर्बृहत्सुतस्य मधुमत्तमः
त्वमग्ने अङ्गीरशोचस्वदेव वीतामः आशन्तमशन्तामाभिरभिष्टिभिः शान्तिस्वस्ति मा कुर्वत शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतु शन्नो द्यावा पृथिवी सम्प्रदाभ्यः शन्ना एधिद्युपदेशं चतुष्पदे प्रब्रह्मैतु सदा नादृतस्य हरिः ओम्।